जय बैद्यनाथ हर हर महादेव, जय बैद्यनाथ हर हर महादेव, जय बैद्यनाथ हर हर महादेव। अहं स्मरामि शिवमेकम् अनादि आद्यं वेदांत वेद्यं अनकपुरुषं नामादि भेदरहितं षड्भावशून्यं संसार रोग हरम औषधम अद्वितीयम। संसार के रोगों का हरण करने वाले अद्वितीय औषधि स्वरूप बाबा बैद्यनाथ ज्योतिर्लिंग की जय जयकार। आदिशक्ति माता जय दुर्गा हृदयापीठ शक्तिपीठ की जय जयकार। हरिहर मिलन सनी श्री हरि नारायण की जय जयकार। जय बैद्यनाथ। हरिः ॐ गणानां त्वा गणपतिगं हवामहे, प्रियाणां त्वा प्रियपतिगं हवामहे, निधीनां त्वा निधिपतिगं हवामहे। पशो मम आहमजानि गर्भतमा त्वमजासि गर्भतं मा अम्बे अम्बिके बालिके न मानयति कश्चन सदसुखः शिवदैकाङ्गाम्बेलवास्मि। ॐ भू ॐ भुवा ॐ स्वाहा। हरि ॐ मा नमस्ते रुद्रमण्यभवतु कैकवे नमः, बाहुभ्यामुदते नमः। जाते रुद्रशिवातनूरघोरा वामचासिनी तया रसनवासन्तमया गिरिशन्ता विजाकशे जामिकं गिरिशन्तास्ते विगतसमे शिवाङ्गिरदताङ्गुरमाहि गङ्गते पुरुषै जगता शिवेन वचसा त्वा गिरिसा छावदामसि यथा नः सर्पमि जगत यक्ष्मगङ्गचुमना असुता अद्यबोधदधिव्रता प्रथमो दैव्यो विकट अहिंस सर्वाञ्जं भयं सर्वास्य जातुधान्यो पराशुभा असौजसाम्र अरुण उदव्रह सुमङ्गलः शेषेण नमोऽस्तु नीलग्रीवाय सहस्राक्षाय ततो जे असृत्वाण हन्तेभ्यो कर्णमः प्रमुञ्च धनमनसो वयो प्रार्थ्यर्जामा जास्यते हर्षैकवा पराता कवर्जनो विशल्यो बाणवाणुदाने सन्मस्य गङ्गतेः जातेः द्रव्येण भगवते धनः दया समान विश्वस्तमया परिभुजा परिधेधनमनो वृणतु विश्वतः अतो जयकुलिस्तवारे अस्मन्निधेयं मा आवदत्य धनस्तु गङ्गसहस्राक्षसते कुलेन निर्जतकल्याणां मुखाशिवो नः सुमना भव नमस्कायुधायानाथाय सुन्दवे भाव्यमुदते नमो बाहुभ्यान्दवधनवने मानो महान्तमुतमानो अर्भटं मान उच्चन्दमुतमानाचितं मानो वदेः पितरं मोदमातरं मानः प्रियास्तनमोर्दमानो नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च त्र्यम्बकं यजामहे सुगन्धिं यजामहे सुगन्धिं पतिवेदनं यमामुदां सत्यो जातं प्रपद्यामि सत्यो जाताय वै नमो नमः। भवे भवेनाति भवे भवश्यमान् भवोद्भवाय नमः वामदेवाय नमो ज्येष्ठाय नमः ज्येष्ठाय नमः जलविकरणाय नमो बलविकरणाय नमो बलाय नमो बलविकरणाय नमः जलभूतकरणाय नमो मनोरमणाय नमः घोरेभ्यो घोरेभ्यो घोरेभ्यः सर्वेभ्यो नमः सर्वरूपेभ्यः विद्महे महादेवाय धीमहि तन्नो रुद्रः प्रचोदयात्। ब्रह्माधिपतिप्रणो।